श्री शिवाष्टोत्तर शतनाम स्तोत्र विनियोगः। ओम अस्य श्री शिवाष्टोत्तर शतदिव्यनाम स्तोत्रमाला मंत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री सदाशिवः परमात्मा देवता गौरी उमा शक्तिः श्री सांब सदाशिव प्रीत्यर्थे जपे विनियोगः। अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्मयामि। ॐ शिवे महेश्वर शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नखः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर् भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तविदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्र विदव्यक्तो सहस्राक्ष सहस्रपात अपवर्ग प्रदोनन्त स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितं शङ्करस्य प्रिया गौरी जप्त्वा शम्भु प्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत्फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्या न संशयः सकृद्वा नामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। अथ ध्यानं शान्ताकारं शिखरिशयनं
नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्मयामि। ॐ शिवे महेश्वर शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नखः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तविदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्र विदव्यक्तो सहस्राक्ष सहस्रपात अपवर्ग प्रदोनन्त स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितं शङ्करस्य प्रिया गौरी जप्त्वा शम्भु प्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत्फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्या न संशयः सकृद्वा नामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं
हृदयकमलमध्ये सन्ततं चिन्मयामि। ॐ शिवे महेश्वर शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नखः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तविदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रविदव्यक्तो सहस्राक्ष सहस्रपात अपवर्गप्रदोऽनन्त स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितां शङ्करस्य प्रिया गौरीं जप्त्वा शम्भुप्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत्फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्या न संशयः सकृद्वा नामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्मयामि। ॐ शिवे महेश्वर शम्भो पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः
उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांको वृषभारूढ़ो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो नखः भुजंगभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर् भगवान् प्रमथाधिपः मृत्युंजय सूक्ष्म तनुर जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुधन्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विक शुद्ध विग्रहः शाश्वतः खंड परशु रजः पाश विमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादंत विदव्यग्रो दक्षाध्वरहरो हरः भगनेत्र विदव्यक्तो सहस्राक्ष सहस्रपात अपवर्ग प्रदोनंत स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितां शंकरस्य प्रिया गौरी जप्त्वा शंभु प्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत्फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्या न संशयः सकृद्वा नामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्मयामि। ॐ शिवे महेश्वर शम्भो पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांको वृषभारूढ़ो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च
सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो नखः भुजंगभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर् भगवान् प्रमथाधिपः मृत्युंजय सूक्ष्म तनुर जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारु विक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुधन्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विक शुद्ध विग्रहः शाश्वतः खंड परशु रजः पाश विमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादंत विदव्यग्रो दक्षाध्वरहरो हरः भगनेत्र विदव्यक्तो सहस्राक्ष सहस्रपात अपवर्ग प्रदोनंत स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितां शंकरस्य प्रिया गौरी जप्त्वा शंभु प्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत्फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्या न संशयः सकृद्वा नामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्मयामि ॐ शिवे महेश्वर शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांको वृषभारूढ़ो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो नखः भुजंगभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर् भगवान् प्रमथाधिपः मृत्युंजय सूक्ष्म तनुर
जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तविदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्रविदव्यक्तो सहस्राक्ष सहस्रपात अपवर्गप्रदोऽनन्त स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितां शङ्करस्य प्रिया गौरीं जप्त्वा शम्भुप्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत् फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्या न संशयः सकृद्वा नामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्मयामि ॐ शिवे महेश्वर शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नखः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तविदव्यग्रो
दक्ष्याध्वरहरो हरः भगनेत्र विदव्यक्तो सहस्राक्ष सहस्रपात अपवर्ग प्रदोनन्त स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितां शङ्करस्य प्रिया गौरीं जप्त्वा शम्भु प्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत्फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्या न संशयः सकृद्वा नामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभाङ्गं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्मयामि ॐ शिवे महेश्वर शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नखः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तविदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्र विदव्यक्तो सहस्राक्ष सहस्रपात अपवर्ग प्रदोनन्त स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितां शङ्करस्य प्रिया गौरीं जप्त्वा शम्भु प्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं
प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत् फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्त्या न संशयः सकृद्वानामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते। अथ ध्यानं शान्ताकारं शिखरिशयनं नीलकण्ठं सुरेशं विश्वाधारं स्फटिकसदृशं शुभ्रवर्णं शुभांगं गौरीकान्तं त्रितयनयनं योगिभिर्ध्यानगम्यं वन्दे शम्भुं भवभयहरं सर्वलोकैकनाथं धवलपुष्पमिन्दोरमण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं हरिणपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्मयामि। ॐ शिवे महेश्वर शम्भुः पिनाके शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषांको वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञयमः सोमः पंचवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षः गिरीशो गिरिशो नखः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर् भगवान् प्रमथाधिपः मृत्युञ्जय सूक्ष्मतनुर जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणु रहिर्बुध्न्यो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशो रजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषादन्तविदव्यग्रो दक्ष्याध्वरहरो हरः भगनेत्र विदव्यक्तो सहस्राक्ष सहस्रपात अपवर्ग प्रदोनन्त स्तारकः परमेश्वरः एतदष्टोत्तरं नाम्नां शतमाम्नाय संवितं शङ्करस्य प्रिया गौरीं जप्त्वा शम्भुः प्रसाददां त्रैकाल्यमन्वहं देवी वर्षमेकं प्रयत्नतः अवापसा शरीरार्धं प्रसादाच्छूलपाणिनः यस्त्रिसन्ध्यं पठे नित्यं नाम्नामष्टोत्तरं शतं शतरुद्रत्रिरावृत्यां यत् फलं लभते नरः तत्फलं प्राप्नुयात् नित्यं मेकावृत्त्या न संशयः सकृद्वानामभिः पूज्यं कुलकोटिं समुद्धरेत् बिल्वपत्रैः प्रशस्तैश्च पुष्पैश्च तुलसीदलैः तिलाक्षतैर्यजेद्यस्तु
जीवनमुक्तो न संशयः नाम्नामेषां पशुपते रेकमेवापवर्गदम् अन्येषां चावशिष्टानां फलं वक्तुं न शक्यते।